चक्षु गोत्रादयः शरीरावयवः प्रबलाः भवन्ति। पारस्कर्विः सूत्रे संस्कारस्य आवश्यकतां व्याख्याय मन्त्रजपेन स एष संस्कारः कर्तव्यम् इति उक्तम् अस्ति। पारस्कर्विः सूत्रे अन्य ग्रन्थेषु 16 संस्काराः भवन्ति, परञ्च पारस्कर्विः सूत्रे गुरुवरः 13 संस्काराः भवन्ति। बालस्य तेजः वर्धनाय एष संस्कारः अत्यावश्यकम् अस्ति। धर्मग्रन्थेषु घृतयुक्तेन भोजनेन वा तण्डुलेन वा दधिमधुसंयुक्तेन त्रिसंयोगेन वा भोजयितुं विधीयते। मास्यान्नप्रशनं जन्मनद्य कर्मास्ततीरं ब्रह्मवर्चसकामो धृतौदनं तेजस्तमो दधिमधुघृत मिष्ठमन्नां प्रश्यते ये षष्ठीदिनं। बालस्य दीर्घायु सौन्दर्य कल्याणं च सुनिश्चितं। चूडाकरण संस्कारस्य आवश्यकतां न निराकर्तुं शक्यते। अस्मिन् विषये आचार्य सुश्रुतस्य वचनं द्रष्टव्यम्। आचार्य सुश्रुतस्य मतं यत् केशच्छेदनं सुन्दरं च प्रेरणादायकं च भवति। येन केशेन खादिशोधनेन आनन्दः ऊर्जितं पापशमनं च भवति। उपनयन बालस्य ज्ञानं प्राप्त्यर्थं क्रियते। बालस्य विकासेन चरित्रनिर्माणेन च सम्बन्धम् अस्ति। एतदर्थं बालकं गुरुकुलं प्रति गुरुं मिलितुं नीयते। गुरुकुलस्य उपस्थितया एव ज्ञानं प्राप्यते। अस्य समारोहस्य अनन्तरमेव गुरुकुलस्य प्रवेशः सम्भवति। अस्मिन् समारोहे बालकः आचार्यस्य समीपे निवसन वेदानां पूर्णशिक्षां जीवनाय उपयोगिनां बहुमूल्यं नैतिकमूल्यं च ज्ञायते। उपनयन समारोह अत्यावश्यकम् अस्ति। येन बालकः गुरुकुले शिक्षां प्राप्नुयात्। क्षमावर्तन समारोह आवश्यकः। यत् गुरुकुले वेदानां शिक्षणम् अध्ययनं च सम्पन्नं कृत्वा एव शिष्य गृहं प्रति सज्जः भवति। वेद समाप्य श्रीयत ब्रह्मचार्यवाष्टचत्वरी दर्शकम्। अथर्ववेदे उक्तं यत् वेदानाम् अध्ययनं सम्पन्नं कृत्वा गृहजीवने संक्रमणं कृत्वा स्नानादि संस्कारं सम्पन्नं कृत्वा शुभगुणकर्मणि स्वीकृत्य समावर्तन समाप्तिः आवश्यकी भवति। गृहस्थाश्रमस्य समाजे सर्वोच्च स्थानं वर्तते। गृहस्थ आश्रमस्य आधार विवाह एवं विवाह समारोहद्वारा वर वधूयोः समाजे अतीव उत्तरदायी अधिकारः दीयते। ततः यथा भगवान् विष्णु सर्वान् पोषयति च तथैव विवाहद्वारा वधू विवाहयज्ञ संस्कारेण बद्धा स्वकुटुम्बस्य प्रत्येकं सदस्यं यथा योग्यं पोषणं च कर्तुं प्रवृत्ताः भवन्ति। स्त्रीधारायाः पुरुषधारायाः सह संयोजयित्वा स्त्रीणां मुक्तिप्राप्ति